श्रीगणेशाय नमः। अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु। येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे एतां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। अथ श्रीरामाष्टकम्। भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयम्। जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह राममद्वयम्। निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयम्। सह प्रपञ्चकल्पितं ह्यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयम्। निष्प्रपञ्च निर्विकल्प निर्मलं निरामयं चिदेकरूपसन्ततं भजेह राममद्वयम्। भवाब्धिपोतरूपकं ह्यशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयम्। महान् वाक्यबोधकैर्विराजमान वाक्पदैः परब्रह्मव्यापकं भजेह राममद्वयम्। शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदैशिकं भजेह राममद्वयम्। रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः। विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम्। अथ श्री शनि वज्रपञ्जर कवच विनियोगः। ॐ अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः। श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः। श्री कश्यप ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्री शनैश्चर देवतायै नमः। हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः। सर्वाङ्गे ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे
शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्री हनुमत श्रीराम श्री शनिदेवार्पणमस्तु। अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत संकटात्। अथ श्री रामाष्टकम्। भजे विशेष सुंदरं समस्त पाप खंडनं स्वभक्तचित्तरंजनं सदैव राममद्वयम् जटाकलाप शोभितं समस्त पापनाशकं स्वभक्तभीतिभञ्जनं भजेह राममद्वयम् निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयम्
सह प्रपंच कल्पितं ह्यनामरूपवास्तवम् निराकृतिं निरामयं भजेह राममद्वयम् निष्प्रपंच निर्विकल्प निर्मलं निरामयम् चिदेकरूप संततं भजेह राममद्वयम् भवाब्धिपोतरूपकं ह्यशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयम् महान् वाक्यबोधकैर्विराजमान वाक्पदैः परब्रह्म व्यापकं भजेह राममद्वयम् शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमान दैशिकं भजेह राममद्वयम् रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् अथ श्री शनि वज्रपंजर कवच विनियोगः ओम अस्य श्री शनैश्चर वज्रपंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे ध्यानम् नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ओम श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः श्री हनुमत श्रीराम श्री शनिदेवार्पणमस्तु। अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणम्
धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु। येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे एतां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। अथ श्रीरामाष्टकम्। भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयम्। जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह राममद्वयम्। निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयम्। सह प्रपञ्चकल्पितं ह्यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयम्। निष्प्रपञ्च निर्विकल्प निर्मलं निरामयं चिदेकरूपसन्ततं भजेह राममद्वयम्। भवाब्धिपोतरूपकं ह्यशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयम्। महान्वाक्यबोधकैर्विराजमानवाक्पदैः परब्रह्मव्यापकं भजेह राममद्वयम्। शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदैशिकं भजेह राममद्वयम्। रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः। विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम्। अथ श्री शनि वज्रपञ्जर कवच विनियोगः। ॐ अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः। श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः। श्री कश्यप ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्री शनैश्चर देवतायै नमः। हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः। सर्वाङ्गे ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः
नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्री हनुमत श्रीराम श्री शनिदेवार्पणमस्तु। अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। अथ श्री रामाष्टकम्। भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयम् जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह राममद्वयम् निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयम् सह प्रपञ्चकल्पितं ह्यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयम् निष्प्रपञ्च निर्विकल्प निर्मलं निरामयं चिदेकरूपसन्ततं भजेह राममद्वयम् भवाब्धिपोतरूपकं ह्यशेषदेहकल्पितं
गुणाकरं कृपाकरं भजेह राममद्वयम् महान् वाक्यबोधकैर्विराजमान वाक्पदैः परब्रह्म व्यापकं भजेह राममद्वयम् शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहम् विराजमान दैशिकं भजेह राममद्वयम् रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् अथ श्री शनि वज्रपञ्जर कवच विनियोगः ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे ध्यानम् नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ओम श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः श्री हनुमत श्रीराम श्री शनिदेवार्पणमस्तु अथ श्री संकटमोचन हनुमानाष्टकम् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः
श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात् अथ श्रीरामाष्टकम् भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयम् जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह राममद्वयम् निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयम् सह प्रपञ्चकल्पितं ह्यनामरूपवास्तवम् निराकृतिं निरामयं भजेह राममद्वयम् निष्प्रपञ्च निर्विकल्प निर्मलं निरामयम् चिदेकरूपसन्ततं भजेह राममद्वयम् भवाब्धिपोतरूपकं ह्यशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयम् महान् वाक्यबोधकैर्विराजमान वाक्पदैः परब्रह्म व्यापकं भजेह राममद्वयम् शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदैशिकं भजेह राममद्वयम् रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् अथ श्री शनि वज्रपञ्जर कवच विनियोगः ओम अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वाङ्गे ध्यानम् नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः
वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्री हनुमत श्रीराम श्री शनिदेवार्पणमस्तु। अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत संकटात्। अथ श्री रामाष्टकम्। भजे विशेष सुंदरं समस्त पाप खंडनं स्वभक्तचित्तरंजनं सदैव राममद्वयं जटाकलापशोभितं समस्त पापनाशकं स्वभक्तभीतिभञ्जनं भजेह राममद्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयं सह प्रपञ्चकल्पितं ह्यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयं निष्प्रपञ्च निर्विकल्प निर्मलं निरामयं चिदेकरूपसन्ततं भजेह राममद्वयं भवाब्धिपोतरूपकं ह्यशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयं महान्वाक्यबोधकैर्विराजमानवाक्पदैः परब्रह्मव्यापकं भजेह राममद्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं
विराजमान दैशिकं भजेह राममद्वयम् रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम्। अथ श्री शनि वज्र पंजर कवच विनियोगः। ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे ध्यानम्। नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ओम श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्री हनुमत श्रीराम श्री शनिदेवार्पणमस्तु। अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि
तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। अथ श्रीरामाष्टकम्। भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयम् जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह राममद्वयम् निजस्वरूपबोधकं कृपाकरं भवापहम् समं शिवं निरञ्जनं भजेह राममद्वयम् सह प्रपञ्चकल्पितं ह्यनामरूपवास्तवम् निराकृतिं निरामयं भजेह राममद्वयम् निष्प्रपञ्च निर्विकल्प निर्मलं निरामयम् चिदेकरूपसन्ततं भजेह राममद्वयम् भवाब्धिपोतरूपकं ह्यशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयम् महान् वाक्यबोधकैर्विराजमान वाक्पदैः परब्रह्मव्यापकं भजेह राममद्वयम् शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहम् विराजमानदैशिकं भजेह राममद्वयम् रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम्। अथ श्री शनि वज्रपञ्जर कवच विनियोगः। ओम अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वाङ्गे ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ओम श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि
रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्री हनुमत श्रीराम श्री शनिदेवार्पणमस्तु। अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत संकटात्। अथ श्री रामाष्टकम्। भजे विशेष सुंदरं समस्त पाप खंडनं स्वभक्तचित्तरंजनं सदैव राममद्वयं जटाकलाप शोभितं समस्त पापनाशकं स्वभक्तभीतिभञ्जनं भजेह राममद्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयं सह प्रपञ्चकल्पितं ह्यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयं निष्प्रपञ्च निर्विकल्प निर्मलं निरामयं चिदेकरूप सन्ततं भजेह राममद्वयं भवाब्धिपोतरूपकं ह्यशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयं महान् वाक्यबोधकैर्विराजमान वाक्पदैः परब्रह्म व्यापकं भजेह राममद्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमान दैशिकं भजेह राममद्वयं रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम्। अथ श्री शनि वज्र पंजर कवच।
विनियोगः। ॐ अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्री शनैश्चर देवतायै नमः। हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः। सर्वांगे ध्यानम्। नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चर प्रीतिकरम् सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्री हनुमत श्रीराम श्री शनिदेवार्पणमस्तु। अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ता शक्तिं प्रकटिं कुरु। येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे एतां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्।
इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत सङ्कटात्। अथ श्रीरामाष्टकम्। भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयम् जटाकलापशोभितं समस्तपापनाशकम् स्वभक्तभीतिभञ्जनं भजेह राममद्वयम् निजस्वरूपबोधकं कृपाकरं भवापहम् समं शिवं निरञ्जनं भजेह राममद्वयम् सह प्रपञ्चकल्पितं ह्यनामरूपवास्तवम् निराकृतिं निरामयं भजेह राममद्वयम् निष्प्रपञ्च निर्विकल्प निर्मलं निरामयं चिदेकरूपसन्ततं भजेह राममद्वयम् भवाब्धिपोतरूपकं ह्यशेषदेहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयम् महान् वाक्यबोधकैर्विराजमान वाक्पदैः परब्रह्म व्यापकं भजेह राममद्वयम् शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहम् विराजमान दैशिकं भजेह राममद्वयम् रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम्। अथ श्री शनि वज्रपञ्जर कवच विनियोगः। ओम अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्री शनैश्चर देवतायै नमः। हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः। सर्वांगे ध्यानम्। नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ओम श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः
अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। श्री हनुमत श्रीराम श्री शनिदेवार्पणमस्तु।